इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः ललितमोहनः तिवारी। आदौ मुख्य वार्ताः। यूसीसी समान नागरिक संहिता इति विषयमभिलक्ष्य संसदीय स्थायी समिति श्वः परिचर्चां विधास्यते। अमरनाथ यात्रार्थं सुरक्षामालक्ष्य भारतीय सैन्यबलं त्रिस्तरीया सुरक्षा प्रणालीं संधारयति। ऋतुविज्ञान विभागेन अद्यारभ्य प्रायद्वीपीय भारतस्य दक्षिणवर्ति क्षेत्रेषु तीव्रवृष्टेः संभावना प्रकटिता। राजधान्यां फ्रांसे संजाते हिंसघटनामालक्ष्य राष्ट्रपति एमैनुएल मैक्रों जर्मनी देशस्य स्वीयां यात्रां स्थगिता। अपि च स्पेन देशस्य मोलार्कायाम् आयोज्यमाणे एटीपी इति टेनिस प्रतियोगितायां योकी भांबरी प्रथमः युगलवर्गीय स्थानं विजितवान्। अथ वार्ताः विशदीकृत्य। समान नागरिक संहितायाः विषये संसदीय स्थायी समितिः श्वः चर्चां करिष्यति। समितेः अध्यक्षः एवञ्च भारतीय जनता पार्टीति दलस्य राज्यस्य सांसदः सुशील मोदिना विज्ञापितं यत् समितिः अस्मिन् प्रकरणे सम्बन्धिपक्षाणां विचारान् अभिज्ञास्यति। तेनोदीरितं यत् उपवेशनमिदं अराजनैतिकम् अस्ति, यतः उपवेशनेऽस्मिन् सर्वे राजनैतिकदलीय सदस्याः सम्मिलिताः भविष्यन्ति। समान नागरिक संहितायां नागरिकेभ्यः समानविधेः निर्माणम् एवञ्च तस्य कार्यान्वयनस्य प्रस्तावः वर्तते। इयं संहिता धर्मलिङ्गाधारेण भेदभावं विना समेषां नागरिकाणां कृते समानरूपेण कार्यान्विता भविष्यति। साम्प्रतं देशे विभिन्न समुदायाः स्वीय विधानानुसारमेव सञ्चालिताः भवन्ति। गतमासस्य चतुर्दश दिनांके विधि आयोगेन नागरिक संहिताया विषये स्वपरामर्शं प्रदानाय जनाः सम्प्रार्थिताः। सामान्यजनाः प्रकरणेऽस्मिन् स्वपरामर्शान् जुलाई मासस्य चतुर्दश दिनांकं यावत् प्रेषयितुं शक्नुवन्ति। दृढ़सुरक्षायां जम्मूकश्मीरे सुरक्षायाः सुदृढ़प्रबन्धेषु वार्षिक अमरनाथ यात्रा सुचारुरूपेण जायमाना अस्ति। अस्यां तीर्थयात्रायां भागग्रहणार्थं देशस्य विभिन्न भागेभ्यः सहस्रशः तीर्थयात्रिणः समागच्छन्ति। अन्तिम प्रतिवेदनानुसारम् एतावता 12,000 श्रद्धालुभिः अमरनाथ गुहायाः दर्शनं विहितम्। घाट्यां बालतल एवञ्च पहलगाम इत्येताभ्यां मार्गाभ्यां 260 दिवसीयायाः वार्षिक तीर्थयात्रायाः समारम्भः अभवत्। भक्तानां कृते सर्वेषु स्थलेषु स्वास्थ्यसेवायाः सर्वेऽपि उपायाः प्रकल्पिताः सन्ति। कष्टमुक्त तीर्थयात्रां प्रकल्पयितुं सुरक्षायाः अपि सुदृढव्यवस्था वर्तते। ऋतुविज्ञान विभागेन अद्यारभ्य दक्षिण प्रायद्वीपीय भारते तीव्रवृष्ट्या सम्भावनाः प्रकटिता अस्ति। अस्मिन् मासे भारतस्य अधिकांशतः पूर्वोत्तर पश्चवर्ति क्षेत्रेषु तीव्रवृष्टिः भविष्यति। ऋतुविज्ञान विभागानुसारम् अस्मिन् नवदौ देशस्य विविधेषु क्षेत्रेषु न्यूनतमं तापमानं सामान्यतः उपरि भविष्यति। अपरतः उत्तरपश्चिमयोः क्षेत्रेषु न्यूनतमं तापमानं सामान्यतः न्यूनतममेव इति सम्भाव्यते। अग्रिमेषु त्रिदिवसावधौ पश्चिमबंगाल सिक्किम बिहार असम मेघालय अरुणाचलप्रदेश कर्णाटक केरल चेत्येषु राज्येषु तीव्रतरा वृष्टिः इति सम्भाव्यते। ऋतुविभागेन एतदपि प्रोक्तं यत् राजस्थान हरियाणा पंजाब इत्येषां राज्यानां कश्चिदेषु क्षेत्रेषु दक्षिणपश्चिम प्रायवृत्रस्य आनेतुं सम्भावना वर्तते। संस्कृतवार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चल दूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। राजधान्यां फ्रांसे संजाते हिंसघटनामालक्ष्य 500 जनाः निगडिताः। गतदिवसे 17-वर्षीयः नाहेलस्य तत्रत्य पञ्चताङ्कार्यं विहितः। अस्यां घटनामालक्ष्य फ्रांसदेशीय राष्ट्रपतिः एमैनुएल मैक्रों जर्मनी देशस्य स्वीयां निर्धारित यात्रां स्थगिता। गुजराते अतिवृष्टिकारणात् केषुचित् स्थलेषु
जलाप्लावस्य स्थितिं समुद्दिश्य गृहमन्त्री अमित शाह मुख्यमन्त्री भूपेन्द्र पटेलेन सह वार्तां कृतवान्। श्रीशाह प्रोक्तवान् यत् राज्य सर्वकारः प्रभावितजनानां साहाय्यार्थं पूर्ण प्रतिबद्धो अस्ति। तेनोदीरितं यत् राष्ट्रिय आपदमोचनबलस्य कार्यकर्तारः आपदोद्धरणकार्येष् संलग्नाः सन्ति। गुजराते अनवरतम् अतिवृष्ट्या केषुचित् भागेषु जलाप्लावस्य स्थिति उत्पद्यते। वृष्ट्याः आधिक्येन राज्ये अधिकांश जलबन्धकेष् जलस्तरः संवर्धितः। महिला एवं बाल विकास मन्त्री स्मृति ईरानी प्रोक्तवती यत् सर्वकारेण विगतेष् नववर्षेष् त्रिलक्षाधिकाः विलुप्त बालकाः अन्वेषिताः। नवदिल्ल्यां बाल संरक्षण सम्बद्धोपवेशनं सम्बोधयता सा उक्तवती यत् केन्द्रेण बालकानां सुरक्षां सुनिश्चेतुं विविध प्रयासाः विहिताः। तया कथितं यत् सर्वकारेण किशोर न्यायाधिनियमे संशोधनं कृतम्। देशे बाल परिग्रहण प्रक्रिया विषये तया कथितं यत् एतेन सम्बद्ध विधेः अपि सरलं कृतम्। पितरौ न्यायालये अगत्वैव बालस्य परिग्रहणं कर्तुं शक्नुयुः। महाराष्ट्रे राजनैतिक विकासमाधृत्य एनसीपी दलस्य नेता अजीत पवारः अद्य राजभवने एकस्मिन् समारोहे मुख्यमन्त्रिपदत्वेन शपथवचनं गृहीतवान्। अधुना राज्येऽस्मिन् मुख्यमन्त्रीद्वयं भविष्यतः। द्वितीयः उपमुख्यमन्त्री देवेन्द्र फडणवीसः वर्तते। अस्मिन् समारोहे छगन भुजबलः धनंजय मुण्डे दिलीप वलसे समेत्य अष्ट अन्य एनसीपी दलस्य मन्त्रिणः मन्त्रिपदस्य शपथवचनं गृहीतवन्तः। अन्ताराष्ट्रिय बौद्ध परिसंघ श्वः नवदिल्ल्यां राष्ट्रिय संग्रहालये आषाढ़ पूर्णिमायां धर्मचक्र प्रवर्तन दिवसत्वेन आमानयिष्यते। कार्यक्रमेऽस्मिन् राष्ट्रपति पदासीनायः द्रौपदी मुर्मू इत्यस्याः दृश्याङ्कन सम्बोधनं भविष्यति। अस्मिन्नवसरे नेपालस्य लुम्बिन्याम् आईबीसी इत्यस्य विशेष परियोजनान्तर्गतम् एकं चलचित्रमपि प्रदर्शयिष्यते। समारोहस्य उद्देश्यं तावत् बुद्धस्य ज्ञानस्य एवं शिक्षायाः भूमिरूपेण भारतस्य ऐतिहासिक धरोहरस्य सम्माननं वर्तते। आषाढ़पूर्णिमा तं दिनं स्मारयति यदा भगवता बुद्धेन वाराणस्यां स्वीय प्रथमोपदेशः प्रदत्तः। विज्ञान एवं प्रौद्योगिकी मन्त्री जितेन्द्र सिंहः प्रोक्तवान् यत् स्टार्टअप इत्यस्य बौद्धिक सम्पदा अधिकार संरक्षणस्य उद्देश्यः नवाचारस्य संवर्धनम् अस्ति। प्रशासनेन नवाचारां रचनात्मकतां च प्रोत्साहितुं स्टार्टअप बौद्धिक सम्पदा संरक्षण इति नामधेया योजना प्रारब्धा कृता आसीत्। भारतेन गतदिने बेंगलुरुनगरे सैफ इति पादकन्दुक प्रतिस्पर्धायाः उपान्त्यचक्रे लेबनानदलं द्वे अंकं विरुध्य चत्वारि इति अंकान्तरालेन पराजितम्। इतः पूर्वं कुवैत दलेन प्रथम उपान्त्यचक्रे बांग्लादेशदलं एकेनैव अंकेन पराभूय अन्त्यचक्रे प्रवेशः कृतः। जुलाई मासस्य चतुर्थे दिनांके अन्त्यचक्रे भारतदलं कुवैत दलेन सह स्पर्धां करिष्यति। मुख्यवार्ताः पुनरेकवारम्। यूसीसी समान नागरिक संहिता इति विषयमभिलक्ष्य संसदीय स्थायी समिति श्वः परिचर्चां विधास्यते। अमरनाथ यात्रार्थं सुरक्षामालक्ष्य भारतीय सैन्यबलं त्रिस्तरीया सुरक्षा प्रणालीं संधारयति। ऋतुविज्ञान विभागेन अद्यारभ्य प्रायद्वीपीय भारतस्य दक्षिण क्षेत्रेषु तीव्रवृष्टेः संभावना प्रकटिता। राजधान्यां फ्रांसे संजाते हिंसघटनामालक्ष्य राष्ट्रपतिः इमैनुएल मैक्रो जर्मनी देशस्य स्वीयां यात्रां स्थगिता। अपि च स्पेन देशस्य मैलोर्कायाम् आयोज्यमाने एटीपी इति टेनिस प्रतियोगितायां यूकी भांबरी प्रथम युगलवर्गीय स्थानं विजितवान्। इति वार्ताः